जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोमति कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणरोचः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंह सूत्रधारः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः शोलपुत्रप्रियसान्दो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धयमोक्षयः भूतावासो गिरावास श्रीनिवास श्रियपरिः अच्युतानन्द गोविन्दो विष्णो वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेव कवचं सर्वदेवशिवामणि इदं कीर्तनं यस्य विष्णोरमिततेजसः विकालय्य परेनित्यं पावं तस्य न विद्यते राजद्वारे परेतोरे सङ्ग्रामेन्दुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो रमते पुत्र विद्वनोतनवान् भवेत् रोगार्तो मुच्यते रोगः तत्त्वो मुच्येत बन्धनात् यत्र इष्टं लोके तत्तत्प्राप्तोऽर्थसंशयः ऐश्वर्यं राजसन्मानं मुक्तिमुक्तिफलप्रदं विष्णो लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करणीतीरे रमया सरमोदरे कल्याणात्मुदगात्राय स्वामिरात्तप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाद्रिसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो